ओम श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बुधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्र धर्मदेवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बुधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्र धर्मदेवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बुधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्र धर्मदेवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बुधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे।
भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे चिदचिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे चिदचिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे चिदचिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे चिदचिद सर्वजन्तूनाम्
आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं
लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बुधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचिद सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। इति श्री लक्ष्मी नारायणाष्टकम् सम्पूर्णम्।